नमस्कारः। संस्कृतभारती द्वारा पत्राचार द्वारा संस्कृतम् इति पाठ्यक्रमान्तर्गतं सज्जीकृतस्य कोविद इत्याख्यस्य चतुर्थपुस्तकस्य 10मे पाठे भवतां स्वागतम्। अद्य वयं संस्कृतसाहित्यकारपरिचयान्तर्गतं संस्कृतगद्यकाराणां परिचयं प्राप्स्यामः। संस्कृतगद्यकाराः। अत्र गद्य इति शब्देन कः अभिप्रायः आदौ इति जानीमः। काव्यस्य रूपद्वयं वर्तते, श्रव्यकाव्यं, दृश्यकाव्यं। पुनश्च श्रव्यकाव्यस्य अपि रूपद्वयं वर्तते, गद्यं पद्यं च। गद्यं किं पद्यं किम् इति जानीमः। श्रव्यकाव्यस्य गद्यं रूपं तद् वर्तते यस्मिन् छन्दोविधानं न वर्तते, अर्थात् छन्दोरहितं रूपम् अथवा छन्दोरहितरचना गद्यम् इति उच्यते। छन्दोयुक्तरचना पद्यम् इति उच्यते। अत्र गद्यकाराणां परिचयविषये संस्कृतसाहित्ये अनेके गद्यकाराः वर्तन्ते। अस्मिन् पाठे वयं सुबन्धु, बाणभट्ट, दण्डी, धनपाल इति चतुर्णां गद्यकाराणां विषये संक्षेपेण अध्ययनं कुर्मः। आदौ सुबन्धु इति गद्यकारस्य विषये पठामः। भवन्तः स्वीयपुस्तकम् उद्घाटयन्तु, 30-200 पृष्ठम् अवलोकयन्तु। संस्कृतग्रन्थकारपरिचयः गद्यकाराः इति पाठे वयं प्रथमं सुबन्धु इति गद्यकारस्य विषये पठामः। सुबन्धुः गद्यकारेषु बहुप्रसिद्धः गद्यकारः वर्तते। सुबन्धुः वासवदत्त इति प्रसिद्धगद्यपुस्तकस्य रचयिता वर्तते। अस्य कालः 6ठं शतकं वर्तते। सुबन्धुः स्वीये ग्रन्थे श्रीपर्वतः इव सन्निहितः मल्लिकार्जुनः इति श्रीशैलविषये उक्तवान्। इत्यतः स्पष्टीभवति यत् एषः दाक्षिणात्यः स्यात् इति विदुषाम् अभिप्रायः वर्तते। अस्य काव्ये वर्णनात्मकः भागः अधिकः वर्तते। यद्यपि सुबन्धुना स्वकाव्ये उपमा, रूपकम्, उत्प्रेक्षा, विरोधाभासः, परिसंख्या इत्यादीनाम् अलङ्काराणाम् उपयोगः कृतः, तथापि श्लेषालङ्कारविषये एतस्य महती प्रीतिः वर्तते। सुबन्धोः भाषा सरला, सुलभा च वर्तते। सुबन्धोः वासवदत्त इति एका एव गद्यरचना वर्तते। इदानीं वयं बाणभट्टस्य विषये पठामः। बाणभट्टः संस्कृतसाहित्ये गद्यकारेषु महत्त्वपूर्णं विशिष्टं च स्थानं सन्धत्ते। संस्कृतसाहित्ये बहूनां कवीनां समयस्थितिविषये स्पष्टता न वर्तते, परन्तु बाणभट्टस्य विषये तथा नास्ति। बाणभट्टः स्वजीवनपरिचयस्य विषये स्वीये ग्रन्थे हर्षचरिते उल्लेखम् अकरोत्। बाणभट्टस्य रचनाद्वयं प्राप्यते, कादम्बरी, हर्षचरितं च। कादम्बरी इति एका कथा वर्तते, हर्षचरितम् आख्यायिका वर्तते। आख्यायिका गद्यविधयाः एकः प्रभेदः वर्तते। हर्षचरितस्य अध्ययनेन बाणभट्टस्य जीवनविषये किञ्चित् ज्ञायते। तद् यथा शोणानदीतीरे विद्यमानं चित्रकूटम् एतस्य जन्मस्थलं वर्तते। एतस्य पितुः नाम चित्रभानुः, मातुश्च नाम राज्यदेवी इति। बाणभट्टः 7मे शतके जन्म लब्धवान्। स्थानेश्वरराज्यस्य हर्षदेवस्य आस्थाने एषः अवर्तत। एषः
स्ववंश परिचयादिकं हर्षचरित नामके ग्रन्थे उल्लिखितवान्। बाणस्य लोकानुभवः विशेषतः अवर्तत। तस्य जीवनं दारिद्र्यमयं न आसीत्। राज्याश्रयादपि तस्य सम्पत्तिः अवर्धत। गुणाढ्येन बृहत् कथायाम् उक्तां कथाम् आधारीकृत्य बाणेन कादम्बरी इति कथा रचिता। कादम्बर्याः समाप्तितः पूर्वम् एव बाणः दिवङ्गतः इति श्रूयते। ततः कादम्बर्याः उत्तरार्धं तस्य पुत्रः भूषणभट्टः रचितवान्। गद्यरचनायां बाणभट्टस्य अपूर्वं सामर्थ्यं वर्तते। बाणभट्टस्य द्वितीया रचना हर्षचरितम् इति वर्तते। हर्षचरितं गद्यकाव्यस्य आख्यायिका इति प्रभेदः वर्तते। हर्षचरिते चक्रवर्तिनः हर्षस्य चरितं वर्ण्यते। यद्यपि अत्र चरित्रवर्णनं क्रियते तथापि हर्षचरिते सर्वे काव्यगुणाः विद्यन्ते। हर्षचरितस्य आदौ बाणेन उच्छ्वासत्रये स्वीया कथा अथवा स्वजीवनपरिचयस्य विषये उक्तम्। बाणस्य विषये एका उक्तिः प्रसिद्धा वर्तते, बाणोच्छिष्टं जगत् सर्वम्। अनया उक्त्या बाणस्य प्रसिद्धेः विषये सारल्येन ज्ञातुं शक्यते। इदानीं वयम् आचार्यदण्डिनः विषये पठामः। गद्यकारेषु आचार्यो दण्डी विशेषं स्थानं बिभर्ति। गद्यकाराणां मध्ये दण्डिनः महत्वपूर्णं स्थानं वर्तते। आचार्यो दण्डी दशकुमारचरितम् इति प्रसिद्धगद्यपुस्तकस्य रचयिता वर्तते। दण्डिनः कालः षष्ठं शतकम् इति श्रूयते। दामोदरस्य पौत्रः एषः काव्यादर्शः इति अलङ्कारलक्षणग्रन्थम् अथ च अवन्तिसुन्दरीकथा इति कथाग्रन्थं लिखितवान्। दण्डिनः भाषा मधुरा सरला सुबोधा च वर्तते। दण्डिनः विषये एका उक्तिः प्रसिद्धा वर्तते, दण्डिनः पदलालित्यम्। अर्थात् आचार्यदण्डिनः वर्णने पदानां लालित्यं प्रसिद्धं वर्तते। उपमादीनाम् अलङ्काराणां प्रयोगे अपि कविः दण्डी अतीव प्रसिद्धः समर्थश्च वर्तते। दण्डी काञ्च्यां वासं करोति स्म इति श्रूयते। गद्यकाव्यक्षेत्रे यथा बाणस्य नाम प्रसिद्धं वर्तते तथैव दण्डिनः नाम अपि सुप्रसिद्धं वर्तते। इदानीं वयं धनपाल इति गद्यकारस्य विषये पठामः। धनपालः तिलकमञ्जरी इति गद्यग्रन्थस्य रचयिता वर्तते। एषः दशम्यां शताब्द्याम् अवर्तत इति विदुषाम् अभिप्रायः। तिलकमञ्जर्यां समरकेतु-तिलकमञ्जर्योः प्रणयकथा वर्णिता वर्तते। धनपालः बाणस्य कीर्तिम् अनुसृतवान्, अतः तिलकमञ्जरी कादम्बर्याः वेषान्तरं वर्तते इति पण्डिताः मन्यन्ते। धनपालेन पैयलच्छी नामकः प्राकृतकोशः अथ च ऋषभपञ्चाशिका नामकः प्राकृतस्तोत्रग्रन्थः अपि रचितः। अनेन प्रकारेण अद्य वयम् अस्मिन् पाठे चतुर्णां प्रसिद्धानां गद्यकाराणां विषये अध्ययनं कृतवन्तः। भवन्तः विस्तरेण इतोपि गद्यकाराणां विषये अध्ययनं कुर्वन्तु। धन्यवादः।